ಮುನಿತ್ರಯಂ ನಮಸ್ಕೃತ್ಯ ತದುಕ್ತಿಃ ಪರಿಭಾವ್ಯ ಚ ವೈಯಾಕರಣ ಸಿದ್ಧಾಂತ ಕೌಮುದೀಯಂ ವಿರಚ್ಯತೆ. ಅಗ್ರಿಮ ಸೂತ್ರಂ ಆದ್ಯಂತೌ ಟಕಿತೌ. ಆದ್ಯಂತೌ ಟಕಿತೌ ಅತ್ರ ಆದ್ಯಂತೌ ಇತ್ಯಸ್ಯ ವಿಗ್ರಹವಾಕ್ಯಂ ಏವಂ ಭವತಿ. ಆದಿಶ್ಚ ಅಂತಶ್ಚ ಆದ್ಯಂತೌ ಇತಿ. ಏವಂ ಟಕಿತೌ ಇತ್ಯಸ್ಯ ವಿಗ್ರಹವಾಕ್ಯಂ ಏವಂ ಭವತಿ. ಟಶ್ಚ ಕಚ ಟಶ್ಚ ಕಚ ಟಕೌ ಟಕೌ ಇತೌ ಯಯೋಃ ತೌ ಟಕಿತೌ ಇತಿ. ಅತ್ರ ಯದ್ಯಪಿ ಟಶ್ಚ ಇತ್ಯತ್ರ ಟಕಾರೋತ್ತರ ಅಕಾರಃ ಶ್ರೂಯತೆ, ಅಕಾರಃ ತತ್ತು ಉಚ್ಚಾರಣಾರ್ಥಂ ಸಹ ಉಚ್ಚಾರಣಾರ್ಥಂ ಏವ ಸ್ವೀಕೃತಃ ವರ್ತತೆ. ಏವಂಚ ಟಶ್ಚ ಕಚ ಟಕೌ ಟಕೌ ಇತೌ ಯಯೋಃ ತೌ ಟಕಿತೌ ಇತಿ. ತತ್ರ ಇತ್ ಪದಸ್ಯ ಶ್ರವಣಾತ್ ಇತ್ಯಿತಿ ಪದಂ ವರ್ತತೆ. ಇತ್ ಪದಂ ತಾವತ್ ಕುತ್ರ ವರ್ತತೆ? ದ್ವಂದ್ವಾಂತೆ ಶ್ರೂಯಮಾಣಃ ವರ್ತತೆ. ತಥಾ ಚ ದ್ವಂದ್ವಾಂತೆ ದ್ವಂದ್ವಾದೌ ಚ ಶ್ರೂಯಮಾಣಃ ಶಬ್ದಃ ದ್ವಂದ್ವಘಟಕಶಬ್ದೈಃ ಪ್ರತ್ಯೇಕಂ ಅಭಿಸಂಬಧ್ಯತೆ ಇತಿ ನಿಯಮಾನುಸಾರೇಣ ತತ್ರ ಕಿಂ ಭವತಿ? ಟಿತ್ ಕಿತ್ ಇತಿ. एवञ्च टकारादपि ककारादपि अन्वयं प्राप्नोति. तथा च आद्यन्तौ टकितौ इत्यस्य अयमर्थः टित् कितौ यस्य उक्तौ तस्य क्रमात् अन्तावयवौ स्तः आद्यन्तावयवौ स्तः इति. आद्यवयवः अन्तावयवः इति. अस्य उदाहरणं यदि पश्यामः तर्हि स्फुटीभविष्यति. इदानीं डहसि दुट् इति वदति. डहसि दुट् इति. डहसि दुट् इत्यत्र किं वक्ति? सकारे परे डह डकारस्य दुट् आगमः भवति इति. तत्र दुट्टागमः डकारस्य भवति इत्युक्ते कुत्र भवति? डकारात् अनन्तरं भवति वा अथवा डकारात् पूर्वमेव भवति वा इति तत्र नियमः नास्ति. डहसि दुट् इत्येव केवलम् उक्तवन्तः. तथा च डहसि दुट् इत्यत्र डकारात् परे भवति उत पूर्वं भवति इति नियमः नास्ति. यत्र नियमः नास्ति अनियमे नियमकारिणी भवति एषा परिभाषा. तथा च इदं सूत्रं नियमनं करोति. आद्यन्तावयवौ स्तः अर्थात् टित् कितौ अर्थात् टकारः यदि इद्भवति तदा आद्यवयवः भवति. यदा ककारः इद्भवति तदा किं भवति? तदा तु तस्य अर्थात् अन्तावयवः भवति इति. तथा च डहसि दुट् इत्यत्र सकारस्य यद्यपि डकारस्य न तत्र डात् परस्य सस्य दुट् इति सकारस्य दुट् भवति. सकारस्य आदौ वा अन्ते वा भवति इत्युक्ते टित्वात् आदावेव भवति. तथा च आदौ यदि भवति तदा किं भवति? सकारस्य अवयवः भवति. सः सकारस्य अवयवः भवति. एवञ्च सकारस्य अवयवत्वेन तदा उदाहरणं भवति षड् ध सन्तः इति. दुट्टागमे सति षड् ध सन्तः इति भवति. तथा च अवयवत्वेन आगच्छति. अवयवत्वेन यदि आद्यवयवः न स्यात् तर्हि अनन्तरं किं भवति? जलां जष्जषीति जलां जष्ट्वं भवति. जष्ट्वं. तथा च जष्ट्वं यदा भवति षड् थ सन्तः इति भवति. यदि तु अवयवः न भवति तदा जलं जष्ट्वं न स्यात्. अतः अवयवत्वेन आगच्छति इति व्याख्यानं कर्तव्यम् इति. अनन्तरं ककारः यदि इत् भवति तदा तस्य उदाहरणं किम् इत्युक्ते ङ्णोः कुक्तुक्षरि इति सूत्रम्. ङ्णोः कुक्तुक्षरि तत्र तु कुकु टुकु इति आगमः वक्ति. तत्र उदाहरणं भवति प्राङ् षष्ठः इति. प्राङ् षष्ठः
तत्र प्राङ् षष्ठः इत्यत्र ङ्नोः कुक्टुक्षरि ङकारस्य किं वक्ति कुक् आगमः वक्ति कुक् आगमः ङकारस्य कुक् भवति चेत् कुत्र भवति आदौ उत अन्ते भवति इति प्रश्ने तत्र नियमः नास्ति अतः तत्र किं करोति नियमनं करोति इदं सूत्रम् अतः इदं परिभाषासूत्रम् इति कथ्यते तथा च तत्र प्राङ् इत्यत्र ककारस्य इत्वात् अन्तावयवः भवति तथा च किं भवति प्राङ्क् षष्ठः इति तत्र कुक् इत्यत्र ककारस्य इद्भवति उकारस्य तु उच्चारणार्थम् इति वदन्ति तथा च क इत्येव तिष्ठते प्राङ्क् षष्ठः इति रूपं सिद्ध्यति एवञ्च प्राङ्क् षष्ठः इति रूपं सिद्ध्यति इत्यभिप्रायः अलं तावदेव तत्र वर्तते नास्ति विशेषः परन्तु अनन्तरं सूत्रं वक्ति मिदचोन्त्यात् परः मितु अचः अन्त्यात् परः इति चतुष्पदात्मकं सूत्रं मित् अचः अन्त्यात् परः इति अत्र सूत्रस्य अयमर्थः अचां मध्ये यः अन्त्यः तस्मात् परः तस्यैव अन्तावयवः मित् स्यात् इति इदानीं ककारः इद्भवति चेत् अन्त्ये भवति एवं टकारः इद्भवति चेत् आदौ भवति इत्युक्तवन्तः यदि मकारः इद्भवति तदा कुत्र भवति इति नियमः नास्ति तस्य नियमनं कर्तुम् इदं सूत्रम् आरभते अत्र अचः इत्यस्ति सूत्रे अचः इति यद्वर्तते अचः इति षष्ट्यन्तम् इति स्वीकर्तव्यं सा च षष्ठी निर्धारणषष्ठी इति कथ्यते निर्धारणषष्ठी विभक्तिः अत्र वर्तते इति निर्धारणषष्ठी नाम यतश्च निर्धारणम् इति सूत्रेण अत्र षष्ठी विभक्तिः आगता निर्धारणषष्ठी नाम का इत्युक्ते समुदायात् एकस्य पृथक्करणं निर्धारणम् इति कथ्यते समुदायात् इदानीं गवां बहुक्षीरा नीला इति वदामः गवां बहुक्षीरा नीला इति यदि वदामः तत्र गवाम् इति या षष्ठीविभक्तिः श्रूयते सा षष्ठीविभक्तिः निर्धारणषष्ठीविभक्तिः निर्धारणं नाम समुदायात् गवाम् इत्युक्ते गोसमुदायात् पृथक्करणम् अर्थात् नीलागौः बहुक्षीरा इत्युक्ते गवां मध्ये एषा नीलागौः बहुक्षीरं ददाति इत्यभिप्रायः बहुक्षीरं ददाति इति तथा च तत्र गवां बहुक्षीरा नीला इत्युक्ते गवां मध्ये एषा गौः नीला गौः बहुक्षीरा इत्यभिप्राय अर्थात् तस्य पृथक् क्रियते एवमेव अत्रापि अचः इति षष्ट्यन्तम् अत्र यद्यपि एकवचनम् अविवक्षितं समुदाये एकवचनं तथा च तत्र किं भवति अचः इत्युक्ते अत्समुदाये इत्यर्थः अत्समुदाये अन्त्यः कः भवति अचेव भवति इदानीं मनुष्याणां समुदाये अन्त्यः कः भवति मनुष्य एव भवति गवां समुदाये अन्त्यः कः भवति गौः एव भवति एवमेव अचाम् इदानीम् अच् समुदायेषु अन्त्यः अच्येव भवति इति कृत्वा अचां मध्ये यः अन्त्यः तस्मात् परः तस्यैव अन्तावयवः मित् स्यात् इति एवं सूत्रार्थः सम्पद्यते अस्य उदाहरणं तु एवं भवति इदानीं ज्ञानानि इत्यस्ति ज्ञानानि इति तत्र ज्ञानानि इत्यत्र तावत् एवं भवति तत्र ज्ञान इति शब्दः ज्ञान इति ज्ञानशब्दस्य बहुवचने जस् प्रत्ययः भवति जस् प्रत्यये सति जस् प्रत्ययस्य जश्शसो षि इति सूत्रेण जश्शसो षि एवञ्च तेन सूत्रेण जस् प्रत्ययस्य षि इत्यादेशः भवति
एवम् आदेशे सति जस् प्रत्ययस्य शिहि जस्सशो शिहि इति शि आदेशः भवति। शि इति आदेशे सति किं भवति? ज्ञान शि इत्यत्र शकारः लशक्वतद्धिते अनेन सूत्रेण यद्भवति इ इत्येव तिष्ठते, इ इत्येव तिष्ठति। एवञ्च इदानीं ज्ञान इ इत्यवस्थायां किं भवति? नपुंसकस्य जलचः इति सूत्रं वर्तते। नपुंसकस्य जलचः इति सूत्रेण किं वक्ति? तत्र नुमागमं वक्ति। नुमागमं नुम् इति आगमः भवति इति। अर्थात् कस्य भवति नुम् आगमः इति चेत् तत्र वक्ति अचां मध्ये यः अन्त्यः ज्ञान इत्यत्र अच्वर्णः ज्ञकारोत्तर आकारः नकारोत्तर अकारश्च विद्यते। तत्र कुत्र भवति इति चेत् अचां मध्ये यः अन्त्यः, अन्त्यः नाम नकारोत्तर अकारः, तस्मात् परः तस्यैव अन्तावयि, तस्मात् परे आयाति। अर्थात् ज्ञान इत्यत्र नकारोत्तर अकार नकारोत्तरवर्ति अकारस्य परे भवति। एवञ्च नुम् इत्यत्र उकारः उच्चारणार्थः मकारः इद्भवति, न इति तिष्ठति। तथा च न इति उपतिष्ठते। तथा च किं भवति? ज्ञानन् इति रूपं भवति। ज्ञानन् इ इत्यस्ति, ज्ञानन् इति। ज्ञानन् इ इत्यवस्थायां किं भवति? इदानीं तत्र उपदादीर्घः अर्थात् सर्वनामस्थाने च असम्बुद्धौ इति सूत्रेण तत्र किं वक्ति? नान्तस्य उपदायाः दीर्घः इति। नान्तस्य उपदायाः नाम ज्ञानन् इत्यत्र नान्त उपदा नाम अकारः, ज्ञान इत्यत्र नकारोत्तरवर्ति अकारः, तस्य दीर्घः भवति चेत् तत्र किं भवति? ज्ञानानि इति रूपं सिद्ध्यति। एवञ्च अस्य उदाहरणं भवति। अत्र किं वक्ति? भोः अत्र तस्यैव अन्तावयवः इति किमर्थं व्याख्यानं क्रियते? मास्तु तथा। यदि तस्यैव अन्तावयवः इति न वदामः, अवयवत्वं यदि विवक्षां न कुर्मः, तर्हि किं स्यात्? तदा ज्ञानानि इत्यत्र नकारोत्तर अकारस्य सर्वनामस्थाने च असम्बुद्धौ इति सूत्रेण दीर्घः न स्यात्, दीर्घः न स्यात्। कुतः इत्युक्ते तत्र पश्यतु, इदानीं ज्ञान इत्यस्ति, तत्र नपुंसकस्य जलचः इति सूत्रेण नुम् आयाति। नुम् अन्तावयवत्वेन नायाति चेत् तर्हि ज्ञान इत्यस्य अवयवः न भवति नकारः। ज्ञान इत्यत्र अवयवः न भवति चेत् तर्हि किं स्यात्? ज्ञान न इ इत्यवस्थायां तत्र सर्वनामस्थाने च असम्बुद्धौ इत्यत्र किं वक्ति? उपदादीर्घं वक्ति। उपदादीर्घं कदा भवति? उपदा तावत् तदा एव भवति नकारः यदि भवति तस्मात् पूर्वः वर्णः उपदा भवति। तथा च तत्र उपदात्वम् एव अकारस्य नास्ति इति कृत्वा तत्र दीर्घः न स्यात्। अतः तस्यैव अन्तावयवः इति वक्तव्यं। इदानीं नान्तस्य उपदायाः नाम इदानीं ज्ञानन् इति रूपं भवति। ज्ञानन् इत्यवस्थायां तस्य अवयवः एव वर्तते नकारः, तथा च उपदा नाम अकारः भवति इति कृत्वा तस्य दीर्घः आयाति। तथा च ज्ञानानि इति रूपं सिद्ध्यति, ज्ञानानि इति रूपं सिद्ध्यति। अतः तस्यैव अन्तावयवः इति व्याख्यानं कर्तव्यम् इत्यभिप्रायः। भवतु अत्र अचां मध्ये यः अन्त्यः इत्यत्र अचः इति षष्ट्यन्तम् इति स्वीकृतं भवता। अचः इति षष्ट्यन्तम् इति कुतः? मास्तु षष्ठी विभक्तिः इति चेत् तर्हि किं स्यात्? अचः इति पञ्चमी विभक्तिः इति भ्रमः स्यात्। यदि पञ्चमी विभक्तिः इति भ्रमः स्यात् तर्हि किं स्यात्? अन्त्यात् इत्यस्य विशेषणं स्यात्। तथा च अन्त्यात् अचपरः, अन्त्यात् अर्थात् अन्त्यात् अचपरः मिथ्यात् इति सूत्रार्थः स्यात्। एवं सति किं स्यात्? शेमुचादीनाम् इति सूत्रमेव व्यर्थं स्यात्।
शेमुचादीनाम् इति सूत्रे किं वक्ति मुचादीनां नुम् आगमः भवति शप् प्रत्यये परे इति। शप् प्रत्यये परे मुचादीनां मुम् आगमः भवति शेमुचादीनाम् इत्यत्र वक्ति। परन्तु तत्र इदानीं सूत्रार्थः कः सम्पन्नः? अन्त्यादचपरः तस्यैव अन्तावयवः मिथ्यात् इति। अन्त्यादचपरः इति यदि वदामः, मुचु इत्यादिषु धातुषु, मुचु नाम मुचुर्मोक्षणे इत्यादि धातु, तत्र मुचु इत्यत्र अन्त्ये अच् वर्णः वर्तते वा? मुचु इत्यत्र चकारः वर्तते, न तु अन्त्ये अच् वर्णः वर्तते। तथा च मुचादिषु कुत्रापि केऽपि अजन्ताः धातवः एव न सन्ति। तथा च तत्र मुमागमः नाम मुमागमः एव न स्यात्। तथा च तत्सूत्रमेव व्यर्थं स्यात्। अतः तत्र अचः इति पञ्चमी इति न स्वीकरणीया, अपि तु षष्ठी विभक्तिः इति। सा च षष्ठी निर्धारण इति कृत्वा, निर्धारणषष्ठी इति कृत्वा अचां मध्ये यः अन्त्यः तस्मात् परः तस्यैव अन्तावयवः मिथ्यात् इति वक्तव्यम् इत्यभिप्रायः। एवम् अवगतं वा? तथा च एवं भवति, तत्र नास्ति दोषः इति अभिप्रायः। एतावदलम्। अनन्तरं षष्ठीस्थाने योगः इत्यस्ति किञ्चित् व्याख्यानसूत्रं वर्तते, तत् श्वः पश्यामः। भवतु। व्यासाय भवनाशाय व्यासाय शेषाय गुरुराशये सत्याय शुद्धविद्याय मुक्ताय नमः स्वाध्याय शुश्रूषा कृष्णपूजा वन्दे विश्वेशं निश्चितं वन्दे चक्रवर्ती